नमो नमः। आकाशवाण्याः दिल्ली केन्द्रमिदं संस्कृतसौरभम् इति कार्यक्रमे साम्प्रतं वार्ताः श्रूयन्ताम्। अद्यतनीयः विषयो वर्तते संस्कृतरङ्गमञ्चस्य वर्तमानस्थितिः। वार्ताकारो विद्यते डॉक्टर अजयकुमारः। संस्कृतकाव्यस्य नैकाः विधाः प्रसिद्धाः, परं यद्गौरवं महत्त्वं प्रसिद्धिश्च नाट्येन अवाप्ता तत्तु विशिष्टमेव। नाट्यस्य प्रस्तुतिः मञ्चनं वा रङ्गमञ्चे भवति। अद्य वयं नाट्यस्य माध्यमेन संस्कृतरङ्गमञ्चस्य वर्तमानस्थितेः विशदं विवेचनं प्रस्तुवाम। वस्तुतः कविकुलशिरोमणिना महाकविकालिदासेन यदुक्तं काव्येषु नाटकं रम्यं, कथनमिदं काव्यस्य विविधप्रकारेषु नाटकस्य श्रेष्ठत्वम् उपस्थापयति। नाटकस्य रचना कवित्वस्य अन्तिमसीमा अपि निगदिता कैश्चित्। नाटकान्तं कवित्वम् इति आचार्यवामनोऽपि काव्यालङ्कारसूत्रे सन्दर्भेषु दशरूपकं श्रेयः इति प्रतिपादयत्। अत्र कारणमिदं यत् नाट्यं चित्रपटमिव अनेकैः वैशिष्ट्यैः समन्वितम् अस्ति। अन्यासु काव्यविधासु एतादृशाः विशेषताः न दृश्यन्ते। नाट्यस्य उद्देश्यं केवलम् उपदेशकथनं, संवादैः घटनानां निरूपणं, विषयस्य स्थापनं वा न विद्यते। प्रत्युत अभिनयस्य विविधैः प्रकारैः सामाजिकानां रसास्वादः, आनन्दावाप्तिश्च विद्यते। रङ्गमञ्चस्य प्रप्रथमः विशदवर्णयिता आचार्यः भरतः नाट्यशास्त्रे लिखति, न हि रसाधृते कश्चिदर्थः प्रवर्तते। कस्यचित् जनस्य कापि रुचिः भवतु, सः अवश्यमेव नाट्यजगति स्वस्य उपयुक्तं विषयं प्राप्स्यति। किं बहुना नाट्यादतिरिच्य नास्ति किमपि। यदुक्तमाचार्येण न तज्ज्ञानं न तच्छिल्पं न सा विद्या न सा कला नासौ योगो न तत्कर्म नाट्यस्मिन् यन्न दृश्यते। नाट्यम् इति शब्दः नट् धातोः निष्पन्नः। यदा नटः चतुर्विध अभिनयेन, आङ्गिकेन, वाचिकेन, सात्विकेन, आहार्येण च अनुकरणं करोति, तत् नाट्यम् इति उच्यते। रङ्गमञ्चस्य अन्यः एकः प्रसिद्धः आचार्यः धनञ्जयः दशरूपके निगदति यत् अवस्थानुकृतिर्नाट्यम्, अर्थात् अवस्थाविशेषस्य अनुकरणमेव नाट्यं कथ्यते। नाट्यं दृश्यते, अर्थात् रूपम् इव दृगादि इन्द्रियाणां विषयो अस्ति, अतः रूपम् इत्यपि कथ्यते। नटस्य उपरि रामादिपात्राणाम् अवस्थानाम् आरोपणात् तदेव नाटकं रूपं वा शास्त्रीयदृष्ट्या रूपकम् इति कथ्यते। रूपकं तत्समारोपात् इति। नाट्यानां मञ्चनार्थं पर्याप्तं विवरणं नाट्यशास्त्रे प्राप्यते। विविधाः रङ्गाः मञ्च्यन्ते अत्र इति रङ्गमञ्चम्, रङ्गशाला, रङ्गमण्डपं, नाट्यगृहं, रङ्गमञ्चं च इत्येतानि पदानि समानार्थकानि एव। वस्तुतः सभ्यतायाः विकासः यत्र यत्र अभवत् तत्र तत्र रङ्गमञ्चस्य विविधाः रूपाः अपि दृश्यन्ते। आश्चर्यमयं तथ्यम् इदमस्ति यत् तेषु दिनेषु यातायातस्य, सञ्चारस्य च साधनानि तथा विकसितानि न आसन्, तथापि एतेषां रङ्गमञ्चगृहाणां निर्माणशैली प्रायः समाना एव आसीत्। संस्कृतरङ्गमञ्चस्य इतिहासः अत्यधिकं प्राचीनः अस्ति। रङ्गमञ्चस्य प्रारम्भिकः परिचयः वेदेषु प्राप्यते, यत्र अश्विनीकुमारौ अभिनयं कुरुतः। तदनन्तरम् अनेकेषु ग्रन्थेषु रङ्गमञ्चस्य पर्याप्तं विवरणं लभ्यते। संस्कृतरङ्गमञ्चः वर्तमानावस्थां प्राप्तुं मुख्यतया त्रिभ्यः चरणेभ्यः निर्गतः। अत्र एतेषां संक्षिप्तं विवरणम् आवश्यकम्। प्रथमं चरणं संस्कृतरङ्गमञ्चस्य शास्त्रीयकालः आसीत्। प्राचीनतम भारतीय नाट्यकारेषु अन्यतमाः सन्ति। एतैः रचितानि नाट्यानि विभिन्नेषु अवसरेषु सामाजिकानां कार्यक्रमाणां शोभां वर्धन्ते स्म। रङ्गमञ्चस्य द्वितीयं चरणं पारम्परिकः कालः कथयितुं शक्यः। जनाः स्वस्य कलानां, संस्कृतेः च पुनरुत्थानाय, नैतिकमूल्यानां विकासाय च लोकसङ्गीतं, लोकनृत्यं, काष्ठपुत्तलिकाः, छायाप्रदर्शनं, कथित्यादिकाः मौखिकविधाः आरब्धवन्तः। अस्य प्रचारः स्थानीयभाषासु आरब्धः। इह यावत् नाट्यानि
भरतस्य नाट्यशास्त्रे वर्णितविधीनाम् अनुसारं नाट्यकलाकारैः मञ्चितानि भवन्ति स्म। वस्तुतः रङ्गमञ्चस्य तृतीयं चरणम् 18 शताब्द्याः अन्ते औपनिवेशिकयुगे आरब्धम्। अतः कालोऽयं रङ्गमञ्चस्य आधुनिककालः इति नाम्ना प्रसिद्धः अस्ति। अस्मिन् समये रङ्गमञ्चं पाश्चात्यसंस्कृत्या पूर्णतया प्रभावितम् अभवत्। 20 शताब्द्याः उत्तरार्धे जनेषु पुनः भारतीयं रङ्गमञ्चम् अधिकृत्य जागृतिः आगता, येन संस्कृतरङ्गमञ्चः पुनः प्रतिष्ठितः जातः। संस्कृतनाट्य अकादम्याः आश्रयेण अन्ताराष्ट्रियगोष्ठ्याः आयोजनं जातम्। अस्याः प्रथमं कार्यमासीत् यत् अस्माभिः सर्वैः संस्कृतनाट्यस्य रङ्गमञ्चीया प्रस्तुतिः भरतमुनेः नाट्यशास्त्रस्य शिक्षानुसारम् एव कर्तव्या। राष्ट्रियनाट्यविद्यालये अपि एतादृशाः प्रयोगाः जाताः, येषु रङ्गपीठस्य, रङ्गशीर्षस्य, मत्तवारण्याः, कक्षविभागेत्यादीनां निदर्शनं प्राप्यते। भरतमुनेः नाट्यशास्त्रे वर्णितेषु अभिनयविधिषु अपि विशेषतः आङ्गिकस्य अभिनयस्य पद्धतयः नटैः स्वीकर्तुम् आरब्धाः। संस्कृतरङ्गमञ्चं पुनर्जीवयितुं प्रथमः भागीरथः प्रयासः उज्जैननगरे जातः। अस्मिन् उज्जैननगरस्य कालिदास अकादम्याः भूमिका महत्वपूर्णा अस्ति। वर्तमानकाले संस्कृतरङ्गमञ्चस्य या स्थितिः दृश्यते तस्य एकस्मिन् पक्षे पंडित रेवाप्रसादः द्विवेदी, डॉक्टर प्रेमलता शर्मा या संगीतविज्ञान विशेषज्ञा संस्कृतविदुषी चासीत्, आचार्यः कमलेश दत्त त्रिपाठी सदृशाः संस्कृतविद्वांसः सन्ति। अपरपक्षे च नाट्यकलाकाराः, येषु बंसी कौलः, भारतरत्न भार्गवः च सन्ति। कालिदास अकादमी नाट्यगृहे विक्रमोर्वशीयम् इति नाट्यस्य तृतीय अङ्कस्य मञ्चनं जातम्, यस्मिन् प्रेमलतया कमलेश दत्त त्रिपाठिना च निर्देशितं नाट्यमिदं कावल्य नारायण पणिकरेण च प्रस्तुतम्। अनेन स्पष्टं जातं यत् इदानीं संस्कृत नाट्यस्य सुवर्णकालः प्रचलति। अस्मिन्नेव क्रमे राष्ट्रिय संस्कृत संस्थाने यदधुना केन्द्रीयः संस्कृत विश्वविद्यालयो विद्यते, वसन्तोत्सवस्य परम्परा प्रारब्धा। उत्सवोऽयं प्रतिवर्षम् आयोज्यते, यस्मिन् प्रतियोगितारूपेण संस्कृतनाटकानां मञ्चनं जायते। वर्तमानयुगे नैकाः नाट्यमण्डल्यः प्रसिद्धाः जाताः, याः रङ्गमञ्चे संस्कृतनाटकानि प्रस्तुवन्ति। अत्र संस्कृतरङ्गः इति अकादमी संस्कृतविदुषा वीरराघवनेन स्थापिता। अत्र अनेकानि संस्कृतनाटकानि मञ्चितानि। गोवानगरे हिन्दुसङ्घस्य तत्त्वावधाने बहूनि संस्कृतनाटकानि प्रदर्शितानि, येषु च नाट्यगृहं स्थापितं। नाट्यशास्त्रानुसारम् अभिनयविधयः अपि प्रयुक्ताः। नाट्यशास्त्रदृष्ट्या च जीवनस्य अवगमनम्, अभिनयदर्शनं, शृङ्गारदर्शनं च दर्शितम्। बङ्गालस्य राष्ट्रियनाट्यविद्यालये नाट्यशास्त्रानुसारं त्रिधारा नामकं रङ्गमञ्चं विद्यते। अत्र रीता गाङ्गुली महोदयायाः निर्देशने बहूनां नाटकानां मञ्चनं जातम्। गुजरातराज्ये शान्ता गान्धी महोदया गरबाशैल्याः सम्यक् प्रयोगं कृतवती। मध्यप्रदेशात् श्रीमत् कमलवशिष्ठः समर्थः निर्देशकः आसीत्, यः आहार्यस्य अभिनयस्य उत्तमः अभिनेता ज्ञाता च आसीत्। सः स्वनाटकानां मञ्चनार्थं नाट्यशास्त्रानुसारं विधानाम् उत्तमं प्रयोगं कृतवान्। 21 शताब्द्यां निर्मितायाः राष्ट्रिय संस्कृत अकादम्याः भूमिका सम्प्रति संस्कृतनाट्यस्य स्थितिं वर्धयितुं सफला अभवत्। अस्याः अकादम्याः आश्रये संस्कृतनाट्यानां मञ्चनं भव्यरीत्या भवति। अस्य अयं च उत्सवः प्रतिवर्षं भवति। इतोपि अन्याः नैकाः मण्डल्यः, नैकाः संस्थाश्च संस्कृतरङ्गमञ्चम् उन्नतिपथे नेतुम् अग्रेसराः सन्ति, येन संस्कृतरङ्गमञ्चस्य उत्तमस्थितेः अनुमानं कर्तुं शक्यते। अधुना भवद्भिः श्रुता संस्कृतसौरभम् इति कार्यक्रमे संस्कृतरङ्गमञ्चस्य वर्तमानस्थितिविषये वार्ताकारः आसीत् डॉक्टर अजयकुमारः। कार्यक्रमोऽयं साम्प्रतं पूर्णतां याति। नमो नमः।